श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं एकादशाधिक शततमः सर्गः। तासां विलपमानानां तदा राक्षसयोषितां ज्येष्ठपत्नी प्रियादीना भर्तारं समुदैक्षत। दशग्रीवं हतं दृष्ट्वा रामेणाचिन्त्य कर्मणा पतिं मण्डोदरी तत्र कृपणा पर्यदेवयत्। ननु नाम महाबाहो तव वैश्रवणानुज क्रुद्धस्य प्रमुखे स्थातुं त्रस्यत्यपि पुरन्दर। ऋषयश्च महान्तोऽपि गन्धर्वाश्च यशस्विनः। ननु नाम तवोद्वेगात् चारणाश्च दिशो गताः। सत्त्वं मानुषमात्रेण रामेण युधि निर्जितः। नवपत्रपसे राजन् किमिदं राक्षसेश्वर। कथं त्रैलोक्यमाक्रम्य श्रिया वीर्येण चान्वितम्। अविशह्यं जगानत्वा मानुषो वनरोचरः वनगोचरः। मानुषानाम विषये चरतः कामरूपिण। विनाशस्तव रामेण संयुगे नोपपद्यते। न चैतत् कर्म रामस्य श्रद्दधामि चमुमुखे। सर्वतः समुपेतस्य तव नेमने तेनाभिमर्षणम्। यदैव च जनस्थाने राक्षसैर्बहुभिर्वृतः। खरस्तव हतो भ्राता तदैवासौ न मानुषः। यदैव नगरीं लङ्कां दुष्प्रवेशां सुरैरपि प्रविष्टो हनुमान् वीर्यात् तदैव व्यतिता वयम्। यदैव वानरैर्घोरैः बद्धः सेतुमः असेतुर्महार्णवे। तदैव हृदयेनाहं शङ्के रामम् अमानुषम्। अथवा रामरूपेण कृतान्तः स्वयमागतः। मायां तव विनाशाय विधाया प्रति तर्किताम्। अथवा वासवेन त्वं दर्शितोऽसि महाबल। वासवस्य तु का शक्तिस्त्वां द्रष्टुमपि संयुगे। महाबलं महावीर्यं देवशत्रुं महौजसं। व्यक्तमेष महायोगी परमात्मा सनातनः। अनादिमध्यनिधनो महतः परमो महान्। तमसः परमो दाता शङ्खचक्रगदाधरः। श्रीवत्सवक्षा नित्य श्रीरजय्य शाश्वतो ध्रुव। मानुषं रूपमास्थाय विष्णुः सत्यपराक्रमः। सर्वैः परिवृतो देवैर्वानरस्त्वमुपागतैः। सर्वलोकेश्वर श्रीमान् लोकानां हितकाम्यया। स राक्षसपरिवारं देवशत्रुं भयावहम्। इन्द्रियाणि पुरा जित्वा जितं त्रिभुवनं त्वया। स्मराद्भिरिव तत्रैमिन्द्रियैरेव निर्जितः। यदैव हि जनस्थाने राक्षसैर्बहु वृतः। करस्तु निहतो भ्राता तदा रामो न मानुषः। यदैव नगरीं लङ्कां दुष्प्रवेशां सुरैरपि प्रविष्टो हनुमान् वीर्यान् तथैव व्यतिता वयम्। क्रियतामविरोधस्य अविरोधश्च राघवेनेति यन्मया उच्यमानं न गृह्णासि तत्येयं व्युष्टिरागताम्। अकस्माच्चापि कामोऽसि सीतां राक्षसपुङ्गव। ऐश्वर्यस्य विनाशाय देहस्य स्वजनस्य च। अरुन्धत्या विशिष्टां तां रोहिणीश्याश्चापि दुर्मते। सीतां दर्शयता मान्यां त्वया ह्यसदृशं कृतं। वसुधाया हि वसुधां श्रिया श्रीं भर्तृवत्सलाम्। सीतां सर्वानवद्याङ्गी मरण्ये विजने शुभाम्।
आनयित्वा तु तां दीनां छद्मनात् छद्मनात् मस्म दूषणम् अप्राप्यतं चैव कामं मैथिली संगमे कृतं पतिव्रतायास्तपसा नूनं दग्धोऽसि मे प्रभो तदैव यन्न दग्धस्त्वं दर्शयन्स्तनुमद्यतां मत्तयाम् दर्शयन्स्तनुमत्तमां देवा बिभ्यति ते सर्वे सेन्द्रासाग्निपुरोगमाः अवश्यमेव लभते फलं पापस्य कर्मणः भर्तः पर्यागते काले कर्ता नास्त्यत्र संशयः शुभमाप्नोति पापकृत् पापमश्नुते विभीषण सुखं प्राप्तस्त्वं प्राप्तः पापमीदृशं सन्त्यन्त्या प्रमदास्तुभ्यं रूपेणाभ्यतिकास्ततः अनङ्गवशमापन्नस्त्वं तु मोगा मोहान्न बुध्यसे न कुलेन न रूपेण न दाक्षिण्येन मैथिली मयाधिका मया तुल्या मा तत्तु मोहान्न बुध्यसे सर्वदा सर्वभूतानां नास्ति मृत्युरलक्षणः तव तद्वदयं मृत्युर्मैथिली कृतलक्षणः सीता निमित्तजो मृत्युस्त्वया दुरादुषाहृतः मैथिली सह रामेण विशोका विहरिष्यति अल्पपुण्यात्वं घोरे पतितशोकसागरे कैलासे मन्दरे मेरौ तथा चैत्ररथे वने देवोद्यानेषु सर्वेषु विहृत्य सहिता त्वया विमानेनानुरूपेण तुलया श्रिया पश्यन्ति विविधान् देशान् तां स्तान् चित्रस्त्र गम्भरा भ्रंशिता कामभोगेश्च भोगेभ्यः सास्मि वीरवधा तव सैवान्येवास्मि संवृत्ता दिग्राज्ञां वञ्चञ्चलां श्रियं हाराजन् सुकुमारं ते सुत्वक्स मुन्नसं कान्तिश्रीद्युतिभिः तुल्यं इन्दुपद्मनिवाकरैः किरीटकूटोज्ज्वलितं ताम्रास्यं दीप्तकुण्डलं मदव्याकुललोलाक्षं भूत्वा यत्पानभूमिषु विविधस्त्रग्धरं चारु वल्गुस्मितकथं शुभम् तदेवाद्यतवैवं हि वक्त्रं न भ्राजते प्रभो रामसायक निर्भिन्नं रक्तं रुधिरविस्त विस्रवैः विशीर्ण मेदोमस् तिष्कं रूक्षं स्यन्दन रेणुभिः हापश्चिमा मे सम्प्राप्ता दशावैधव्यदायिनी या मया सीन्न सम्बुद्धा कदाचिदपि मन्दया पिता दानक्राजो मे भर्ता मे राक्षसेश्वरः पुत्रो मे शक्र निर्जेता इत्यहं गर्विता भृशं दप्तरिमतना क्रूरा प्रख्यात बलपौरुषाः अकुतश्चिद्भ्या नाता ममेत्यासीन्मतिर्ध्रुवां तेषामेवं प्रभावानां युष्माकं राक्षसर्षभाः कथं भयमसम्बुद्धं मानुषादि इदमागतं स्निग्धेन्द्रनीलनीलं तु प्राशुषैलोपमम् लोपमं महान् केयूरा गदवैदूर्यम् उक्ताहारस्रगुज्ज्वलं कान्तं विहारेष्वधिकं दीप्तं संग्राम भूमिषु भाग्याभरणभाभिर्यद्विद्युद्भिरिव
तोयदं तदेवाद्य शरीरं ते तीक्ष्णैर्नैकचरैश्चितं पुनर्दुर्लभसंस्पर्शं परिष्वक्तुं न शक्यते श्वाविधशलशललैर्युक्तं लग्नैर्बाणैर्निरन्तरं कर्पितैर्मर्मसुभृशं सञ्छिन्नस्नायुबन्धनं क्षितौ निपतितं राजन् श्यामं वै रुधिरच्छवी वज्रप्रहारमाभितो विकीर्णैव पर्वतः हा स्वप्नः सत्यमेद्वेदम् त्वं रामेण कथं हतः त्वं मृत्योरपि मृत्युः स्या कथं मृत्युवशं गतः त्रैलोक्यम वसुभोक्तारं त्रैलोक्ययोद्विवेगतं महत् जेतारं लोकपालानां क्षेप्तारं शङ्करस्य च दृप्तानां निग्रहीतारम् आविष्कृतपराक्रमं लोकक्षोभयितारं च साधु विदारणम् ओजसा दृप्तवाक्यानं वक्तारं रिपुसन्निधौ स्वयूतभृत्यगोप्तारं हान्तरं भीमकर्मणां इनतरं दानवेन्द्राणां यक्षाणां च सहस्रशः विनातक कवचानातु विनातकवचानातु निग्रहीतारमाहवे नैकयज्ञविलोप्तारं त्रातारं स्वजनस्य च धर्मव्यवस्था भूता बेतारं मायास्रष्टारमाहवे देवासुरनृकन्यानां आहर्तारं ततस्ततः शत्रुश्रीशोकदातारं नेतारं स्वजनस्य च लङ्काद्वीपस्य गोप्तारं कर्तारं भीमकर्मणाम् अस्माकं कामभोगानां दातारं रतिनां वरम् एवं प्रभावं भर्तारं दृष्ट्वा रामेण पातितम् स्थिरास्मि या देहमिमं धारयामि हतप्रिया शयनेषु मारेषु शयित्वा राक्षसेश्वर इह कस्मात् प्रसुप्तोऽसि धरण्यां रेणु गुण्ठितः यदा मे तनयशस्तो लक्ष्मणे नेन्द्रजित् युधि तदा त्वभिहता तीव्रमद्य त्वस्मि निपातिता साहं बन्धुजनैर्हीना हीनानातेन च त्वया विहीना कामभोगैश्च शोचिष्ये शाश्वती सदा समाः प्रपन्नो दीर्घमध्वानम् राजन्नद्य सुदुर्गमं नयन् मामपि दुःखार्ताम् न वर्तिष्ये त्वया विना कस्मात् त्वं मां विहायेग कृपणां गन्तुमिच्छसि दीनां विलपति मन्दां किं च मां नाभिभाषसे दृष्ट्वा न कल्वभी क्रुद्धो मामिहाम् अवगुण्ठितां निर्गतां नगरद्वारात् पद्भ्यामेवागतां प्रभो पश्येष्टदारदारास्ते दारांस्ते भ्रष्टलज्जावगुण्ठनान् बहिर्निष्पतितान् सर्वान् कथं दृष्ट्वा न कुप्यसि अयं क्रीडा सहायस्ते नातो लालप्यते जन न चैनमाश्वासयसि किं वा न बहुमन्यसे यास्त्वया विधवा राजन् कृता नैका कुलस्त्रियः पतिव्रता धर्मरता गुरुशुश्रूषवेरताः ताभिः शोकाभितप्ताभिः शप्तः परवशं गतः त्वया विप्रकृताभिश्च तदा शप्तस्तदागतं प्रवादः सत्यमेवायं त्वां प्रति प्रायशो नृप पतिव्रतानां न कस्मात् पतन्त्य
अश्रूणि भूतले कथं च नाम ते राजन् लोकानाक्रम्य तेजसा नारीचौर्यमिदं क्षुद्रं कृतं शौटीर्यमानिना अपनीयाश्रमात् रामं यन्मृगच्छद्मना त्वया आनीता रामपत्नी सा अपनीय च लक्ष्मणं कातर्यं न च ते युद्धे कदाचित् संस्माराम्यहं तत्तु भाग्यविपर्यासा नूनं ते पक्वलक्षणम् अतीतानागतार्थज्ञो वर्तमानविचक्षणः मैथिलीमाहृतां दृष्ट्वा ध्यात्वा निःश्वस्य चायतं सत्यवाक्समहाबाहो देवरो मे यदब्रवीत् अयं राक्षसमुख्यानां विनाशः प्रत्युपस्थितः कामक्रोधसमुत्तेन व्यसनेन प्रसङ्गिना निवृत्तस्त्वत्कृतेनार्थः सोऽयं मूलहरो महान् त्वया कृतमिदं सर्वम् अनाथं राक्षसं कुलं न हि त्वं शोचितव्यो मे प्रख्यातबलपौरुषः स्त्रीस्वभावात् तु मे बुद्धिः कारुण्ये परिवर्तते सुकृतं दुष्कृतं च त्वं गृहीत्वा स्वां गतिं गतः आत्मानमनुशोचामि त्वद्विनाशेन दुःखितां सुहृदां हितकामानां न श्रमं वचनं त्वया श्रुतं वचनं त्वया भ्रातॄणां चैव कात्सन्येन हितमुक्तं दशानन हेत्वर्थयुक्तं विधिवत् श्रेयस्करमदारुणं विभीषणेनाभिहितं न कृतं हेतुमत्वया मारीचकुम्भकर्णाभ्यां वाक्यं मम पितुस्तथा न कृतं वीर्यमत्तेन तस्येदं फलमीदृशं नीलजीमूतसङ्काश पीताम्बरज शुभाङ्गद स्वगात्राणि विनिक्षिप्य किं शेषे रुधिरावृतः प्रसुप्त इव शोकार्तां किं मां न पपति प्रतिभाषसे महावीर्यस्य दक्षस्य संयुगेष्वपत लायिनः यातु धानश्च दौहित्रीं किं मां न प्रतिभाषसे उत्तिष्ठोत्तिष्ठ किं शेषे नवे परिभवे कृते अद्य वै निर्भयालङ्का प्रविष्टा सूर्य रश्मया येन सूदयसे शत्रून् समरे सूर्य वर्चसा वज्रं वज्रधरस्येव सोऽयं ते सततार्चित रणे बहुप्रहरणो हेमं जालपरिष्कृतः परिगो व्यवकीर्णस्ते बाणै छिन्न सहस्रदा प्रियामिवोपसङ्गृह्य किं शेषे रणमेदिनीम् अप्रियामिव कस्माच्च मां नेच्छस्यभिभाषितुं दिगस्तु हृदयं यस्य ममेदं न सहस्रधा त्वय पञ्चत्वमापन्ने फलते शोकपीडितम् इत्येवं विलपन्ति सा बाष्पर्याकुलेक्षणा स्नेहोपस्कन्नहृदया तदा मोहमुपागमं कश्मलामिभिहता सन्ना बभौ सा रावणोरसि सन्ध्यानुरक्ते जलदे दीप्ता विद्युद्दिवोज्ज्वला तथा गतां समुत्थाप्य सपत्न्यस्तां भृशातुरा पर्यवस्थापयामासु रुदत्यो रुदतीं भृशम् किं तेन विदिता देवी लोकानां स्थितिरध्रुवा दशा विभागय पर्याये राज्ञां वै चञ्चलाश्रियः इत्येवमुच्यमाना सा सशब्दं प्ररुरोद स्रपयन्ति तदास्त्रेण स्तनौ वक्त
अस्त्रम मुनिर्बलम सुनिर्बलम एतस्मिन्नन्तरे रामो विभीषणमुवाच संस्कार क्रियतां भ्रातुः स्त्रीगणः परिसान्त्व्यतां तमुवाच ततो धीमान् विभीषण इदं वचः विमृश्यद्बुद्ध प्रश्रितं धर्मार्थसहितं हितं त्यक्तधर्मव्रतं क्रूरं नृशसमनुरुतं तथा नाहमर्हामि संस्कर्तुं परदाराभिमर्शनं भ्रातृरूपो हि मे शत्रुरेष सर्वाहिते रतः रावणो नार्हते पूजां पूज्योऽपि गुरुगौरवान् नृशंस इति मां राम वक्ष्यन्ति मनुजा भुवि श्रुत्वा तस्या गुणात् सर्वे वक्ष्यन्ति सुकृतं पुनः तच्छ्रुत्वा परमप्रीतो रामो धर्म भृतांबर विभीषणमुवाचेदं वाक्यज्ञं वाक्यकोविद तवापि मे प्रियं कार्यं त्वत्प्रभावान् मया जितम् अवश्यं तु क्षमं वाचो मया त्वं राक्षसेश्वर अधर्मानृतसंयुक्तः कामं त्वेष निशाचरः तेजस्वी बलवान् शूरः संग्रामेषु च नित्यशः शतक्रतुमुखैश्चर्वैः श्रूयते न पराजितः महात्मा बलसम्पन्नो रावणो लोकरावणः मरणान्तानि वैराणि निर्वृत्तं नः प्रयोजनम् क्रियतामस्य संस्कारो ममाप्येष तथा तव त्वत्सकाशान् महाबाहो संस्कारं विधिपूर्वकं क्षिप्रमर्हति धर्मेण त्वं यशो भविष्यति भविष्यसि राघवस्य वच श्रुत्वा त्वरमाणो विभीषणः संस्कारयितुमारेभे भ्रातरं रावणं हतं सप्रविश्य पुरीं लङ्कां राक्षसेन्द्रो विभीषणः रावण्यास्याग्निहोत्रं तु निर्यापयति सत्वरं शकटान्दारुरूपाणि अग्नीन् वैरयाजकांस्तथा तदा चन्दनकाष्ठानि काष्ठानि विविधानि च अगरूणि सुगन्धीनि गन्धाशसुरभींस्तथा मणिमुक्ता प्रवालानि निर्यापयति राक्षसः आजगाम मुहूर्तेन राक्षसैः परिवारितः ततो माल्यवता सार्धं क्रियामेव चकार सः सौवर्णीं शिविकां च शिविकां दिव्यामारोप्य क्षैमवाससं रावणं राक्षसीशम् अश्नुवर्णमुखादिद्विजाः तूर्यघोषैश्च विविधैः तुवद्भिश्चाभिनन्दितं पताकाभिश्च चित्राभिः सुमनोभिश्च चित्रिताम् उत्क्षिप्य शिबिकां तां तु विभीषणपुरोगमाः दक्षिणाभिमुखाः सर्वे गृह्य काष्ठानि बेजिरे अग्नयो दीप्यमानास्ते ददाद्वर्युः समीरिताः क्षरणाभिगता सर्वे पुरस्तात्तस्य ते रिपुतेयुः अन्तःपुराणि सर्वाणि रुदमानानि सत्वरं पृष्ट्योनुययुस्तानि अप्लवमानानि सर्वतः रावणं प्रयते देशे स्थाप्यते वृषदुःखिताः चितां चन्दनकाष्ठैश्च पद्मकोशीरचन्दनैः ग्राम्या संवर्तयामासु राङ्कवास्तरणावृतां वर्तते देवविहितो राज्ञो वै पश्चिमः क्रतुः प्रचक्रुराक्षसेन्द्रस्य पितृमेधमनुत्तमं वेदीं च दक्षिणा प्राचीं यथास्थानं च पावकम् पृषदाज्येन सम्पूर्णं स्रुवं स्कन्दे प्रचिक्षुपुः पादयो शकटं प्रापुरूर्वो चालू खलं तदा
दारुपात्राणि सर्वाणि उरणिं चोत्तरारणिं दत्त्वा तु मुसलं चान्यं यथास्थानं विचक्रमुः। शास्त्रदृष्टेन विधिना महर्षिविहितेन च तत्र मेद्यं पशुं हत्वा राक्षसेन्द्रस्य राक्षसाः परिस्तरणिकां राज्ञो घृतात्कां समवेशयन् गन्धैर्माल्यैरलङ्कृत्य रावणं दीनमानसाः विभीषणसहायास्ते वस्त्रैश्च विविधैरपि लाजैरवकिरन्ति स्म बाष्पपूर्णमुखास्वतथा। सददौ पावकं तस्य विधियुक्तं विभीषणः स्नात्वा चैवार्द्रवस्त्रेण विलान्दर्भविमिश्रितान् उदकेन च सम्मिश्रान् प्रदाय विधिपूर्वकं प्रदाय चोदकं तस्मै मूर्ध्ना चैनं नमस्य च। तास्त्रियोरनुनयामास सान्त्वयित्वा पुनः पुनः गम्यतामिति ता सर्वा विविशुर्नगरं ततः प्रविष्टासु पुरीं स्त्रीषु राक्षसेन्द्रो विभीषणः रामपार्श्वमुपागम्य समतिष्ठद्विनीयत विनीतवत् रामोऽपि सहसैन्येन ससुग्रीवसलक्ष्मणः हर्षं लेभेरिपुं हत्वा वृत्रं वज्रधरो यथां ततो विमुक्त्वा सशरं शरासनं महेन्द्र दत्तं कवचं स तन्महन् विमुच्य रोषं रिपुनिग्रहात् ततो रामः स सौम्यत् वपुपागतोरिह। इत्याश्रये श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे एकादश अधिकशततमः सर्गः।